ॐ अथ श्रीविष्णुपञ्जरस्तोत्रम्। हरिरुवाच प्रवक्ष्याम्यधुना ह्येतद्वैष्णवम् पञ्जरम् शुभम्। नमो नमस्ते गोविन्द चक्रम् गृह्य सुदर्शनम्। प्राच्याम् रक्षस्व माम् विष्णो त्वामहम् शरणम् गतः। गदाम् कौमोदकीम् गृह्ण पद्मनाभ नमोऽस्तु ते। याम् याम् रक्षस्व माम् विष्णो त्वामहम् शरणम् गतः। हलमादाय सौनन्दम् नमस्ते पुरुषोत्तम। प्रतीच्याम् रक्ष माम् विष्णो त्वामहम् शरणम् गतः। मुसलम् शातनम् गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्याम् जगन्नाथ भवन्तम् शरणम् गतः। खड्गमादाय चर्मार्थ अस्त्रशस्त्रादिकम् हरे। नमस्ते रक्ष रक्षोघ्न ऐशान्याम् शरणम् गतः। पाञ्चजन्यम् महाशङ्खम् अनुघोष्यम् च पङ्कजम्। प्रगृह्य रक्ष माम् विष्णो आग्नेय्याम् रक्ष शूकर। चन्द्रसूर्यम् समागृह्य खड्गम् चान्द्रमसम् ददा। नैऋत्याम् माम् च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीम् सम्प्रगृह्य श्रीवत्सम् कण्ठभूषणम्। वायव्याम् रक्ष मादेव हयग्रीव नमोऽस्तु ते। वैनतेयम् समारुह्य त्वन्तरिक्षे जनार्दन। माम् रक्षस्वाजित सदा नमस्ते स्वपराजित। विशालाक्षम् समारुह्य रक्ष माम् त्वम् रसातले। अकूपार नमस्तुभ्यम् महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यम् त्वम् बाहुपञ्जरम्। कृत्वा रक्षस्व माम् विष्णो नमस्ते पुरुषोत्तम। एतदुक्तम् शङ्कराय वैष्णवम् पञ्जरम् महत्। पुरा रक्षार्थमीशान्यः कात्यायन्या विषध्वज। नाशायामास सायेन चामरम् महिषासुरम्। दानवम् रक्तबीजम् च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रुन् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना ह्येतद्वैष्णवम् पञ्जरम् शुभम्। नमो नमस्ते गोविन्द चक्रम् गृह्य सुदर्शनम्। प्राच्याम् रक्षस्व माम् विष्णो त्वामहम् शरणम् गतः। गदाम् कौमोदकीम् गृह्ण पद्मनाभ नमोऽस्तु ते। याम् याम् रक्षस्व माम् विष्णो त्वामहम् शरणम् गतः। हलमादाय सौनन्दम् नमस्ते पुरुषोत्तम। प्रतीच्याम् रक्ष माम् विष्णो त्वामहम् शरणम् गतः। मुसलम् शातनम् गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्याम् जगन्नाथ भवन्तम् शरणम् गतः। खड्गमादाय चर्मार्थ अस्त्रशस्त्रादिकम् हरे। नमस्ते रक्ष रक्षोघ्न ऐशान्याम् शरणम् गतः। पाञ्चजन्यम् महाशङ्खम् अनुघोष्यम् च पङ्कजम्। प्रगृह्य रक्ष माम् विष्णो आग्नेय्याम् रक्ष शूकर। चन्द्रसूर्यम् समागृह्य खड्गम् चान्द्रमसम् ददा। नैऋत्याम् माम् च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीम् सम्प्रगृह्य श्रीवत्सम् कण्ठभूषणम्। वायव्याम् रक्ष मादेव हयग्रीव नमोऽस्तु ते। वैनतेयम् समारुह्य त्वन्तरिक्षे जनार्दन। माम् रक्षस्वाजित सदा नमस्ते स्वपराजित। विशालाक्षम् समारुह्य रक्ष माम् त्वम् रसातले। अकूपार नमस्तुभ्यम् महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यम् त्वम् बाहुपञ्जरम्। कृत्वा रक्षस्व माम् विष्णो नमस्ते पुरुषोत्तम। एतदुक्तम् शङ्कराय वैष्णवम् पञ्जरम् महत्। पुरा रक्षार्थमीशान्यः कात्यायन्या विषध्वज। नाशायामास सायेन चामरम् महिषासुरम्। दानवम् रक्तबीजम् च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रुन् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना ह्येतद्वैष्णवम् पञ्जरम् शुभम्। नमो नमस्ते गोविन्द चक्रम् गृह्य सुदर्शनम्। प्राच्याम् रक्षस्व माम् विष्णो त्वामहम् शरणम् गतः। गदाम् कौमोदकीम् गृह्ण पद्मनाभ नमोऽस्तु ते। याम् याम् रक्षस्व माम् विष्णो त्वामहम् शरणम् गतः। हलमादाय सौनन्दम् नमस्ते पुरुषोत्तम। प्रतीच्याम् रक्ष माम् विष्णो त्वामहम् शरणम् गतः। मुसलम् शातनम् गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्याम् जगन्नाथ भवन्तम् शरणम् गतः। खड्गमादाय चर्मार्थ अस्त्रशस्त्रादिकम् हरे। नमस्ते रक्ष रक्षोघ्न ऐशान्याम् शरणम् गतः।
पाञ्चजन्यं महाशङ्खम् अनुघोष्यं च पङ्कजम् प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं ददा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन् वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणम् वायव्यां रक्ष मादेव हयग्रीव नमोऽस्तु ते वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरम् कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्यः कात्यायन्या विषध्वज नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान् एतज्जपन्नरो भक्त्या शत्रुन् विजयते सदा इत्युवाच प्रवक्ष्याम्यधुना ह्येतद्वैष्णवं पञ्जरं शुभम् नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्ण पद्मनाभ नमोऽस्तु ते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः खड्गमादाय चर्मार्थ अस्त्रशस्त्रादिकं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्खम् अनुघोष्यं च पङ्कजम् प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं ददा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन् वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणम् वायव्यां रक्ष मादेव हयग्रीव नमोऽस्तु ते वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरम् कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्यः कात्यायन्या विषध्वज नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान् एतज्जपन्नरो भक्त्या शत्रुन् विजयते सदा इत्युवाच प्रवक्ष्याम्यधुना ह्येतद्वैष्णवं पञ्जरं शुभम् नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्ण पद्मनाभ नमोऽस्तु ते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः खड्गमादाय चर्मार्थ अस्त्रशस्त्रादिकं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्खम् अनुघोष्यं च पङ्कजम् प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं ददा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन् वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणम् वायव्यां रक्ष मादेव हयग्रीव नमोऽस्तु ते वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरम्
कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्यः कात्यायन्या विषध्वज नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान् एतज्जपन्नरो भक्त्या शत्रुन् विजयते सदा इत्युवाच प्रवक्ष्याम्यधुना ह्येतद्वैष्णवं पञ्जरं शुभम् नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्ण पद्मनाभ नमोऽस्तु ते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः खड्गमादाय चर्मार्थ अस्त्रशस्त्रादिकं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्खम् अनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं ददा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन् वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मादेव हयग्रीव नमोऽस्तु ते वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्यः कात्यायन्या विषध्वज नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान् एतज्जपन्नरो भक्त्या शत्रुन् विजयते सदा इत्युवाच प्रवक्ष्याम्यधुना ह्येतद्वैष्णवं पञ्जरं शुभम् नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्ण पद्मनाभ नमोऽस्तु ते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः खड्गमादाय चर्मार्थ अस्त्रशस्त्रादिकं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्खम् अनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं ददा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन् वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मादेव हयग्रीव नमोऽस्तु ते वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्यः कात्यायन्या विषध्वज नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान् एतज्जपन्नरो भक्त्या शत्रुन् विजयते सदा इत्युवाच प्रवक्ष्याम्यधुना ह्येतद्वैष्णवं पञ्जरं शुभम् नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्ण पद्मनाभ नमोऽस्तु ते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः
हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः खड्गमादाय चर्मार्थ अस्त्रशस्त्रादिकं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यं महाशङ्खम् अनुघोष्यं च पङ्कजम् प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शूकर चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं ददा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन् वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणम् वायव्यां रक्ष मादेव हयग्रीव नमोऽस्तुते वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामीन नमोऽस्तुते करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरम् कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्यः कात्यायन्या विषध्वज नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान् एतज्जपन्नरो भक्त्या शत्रुन् विजयते सदा।